Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. The link for the previous parts is given in the description box. Today we will be chanting Srimad Bhagavad Gita. The Bhagavad Gita encourages us to live life with purity, strength, discipline, honesty, kindness, and integrity in order to find our purpose and to live it fully. 11th chapter Vishwarupa Darshana Yoga, that is, Yoga of the vision of the universal form. One who reads will get victory. Adrushta Purvam Rushitosmi Dushtva Bhayena Cha Pravyatitam Manume Tadeva Me Darshaya Deva Rupam Prasida Devesa Jagannivasa Adrushta Purvam Rushitosmi Dushtva Bhayena Cha Pravyatitam Manume Tadeva Me Darshaya Deva Rupam Prasida Devesa Jagannivasa Adruštapurvam Rushitosmi Dushtva Bahena Cha Pravyatitam Manume Tadeva Me Darshaya Deva Rupam Prasida Devesha Jagannivasa Kiritinam Gadinam Chakra Hasta Michami Tvam Drashtu Maham Tadaiva Tenaiva Rupena Chatur Bhujena Sahasra Bhavo Bhava Vishwamurte Kiritinam Gadinam Chakra Hasta Michami Tvam Drashtu Maham Tadaiva Tenaiva Rupena Chatur Bhujena Sahasra Bhavo Bhava Vishwamurte Kiritinam Gadinam Chakrahasta Michami Tvam Drashtumaham Tadaiva Tenaiva Rupena Chaturbhujena Sahasrabhavo Bhava Vishwamurte Shri Bhagavan Uvacha Maya Prasannena Tavarju Nedam Rupam Param Darshita Matma Yogat Tejomayam Vishwa Mananta Madhyam Yanme Tvadanyena Na Dushta Purvam Shri Bhagavan Uvacha Maya Prasannena Tavarju Nedam Rupam Param Darshita Matma Yogat Tejomayam Vishwa Mananta Madhyam Yanme Tvadanyena Na Dushta Purvam Shri Bhagavan Uvacha Maya Prasannena Tavarjunedam Rupam Param Darshitamatma Yogat Tejomayam Vishwamanantamadhyam Yanme Tvadanyena Naduštapurvam Na Veda Yajna Dhyayanairna Danair Nacha Kriyabhirna Tapo Bhirugraihi Evam Rupa
शक्य अहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीर न वेदयज्ञाध्ययनैर्न दानैर्न च क्रियाभिर्न तपोभिरुग्रैः एवं रूप शक्य अहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीर न वेदयज्ञाध्ययनैर्न दानैर्न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपशक्य अहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीर मा ते व्यथा मा च विमूढ भावो दृष्ट्वा रूपं घोरमीड्रुममेदं व्यपेतभिः प्रीतमनाः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य मा ते व्यथा मा च विमूढ भावो दृष्ट्वा रूपं घोरमीड्रुममेदं व्यपेतभिः प्रीतमनाः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमीड्रुममेदं व्यपेतभिः प्रीतमनाः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच इत्यर्जुनं वासुदेवस्तदोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा सञ्जय उवाच इत्यर्जुनं वासुदेवस्तदोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा सञ्जय उवाच इत्यर्जुनं वासुदेवस्ततोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दुष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः अर्जुन उवाच दुष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः अर्जुन उवाच दुष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः
सचेता प्रकृतिं गतः। श्रीभगवान् उवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। श्रीभगवान् उवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। नाहं वेदैर्न तपसा न दानेन न चेज्यया शक्य एवं विदो द्रष्टुं दृष्टवानसि मा यथा। नाहं वेदैर्न तपसा न दानेन न चेज्यया शक्य एवं विदो द्रष्टुं दृष्टवानसि मा यथा। नाहं वेदैर्न तपसा न दानेन न चेज्यया शक्य एवं विदो द्रष्टुं दृष्टवानसि मां यथा। भक्त्या त्वनन्यया शक्य अहमेवं विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप। भक्त्या त्वनन्यया शक्य अहमेवं विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप। भक्त्या त्वनन्यया शक्य अहमेवं विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप। मत्कर्म कृन्मत् परमो मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव। मत्कर्म कृन्मत् परमो मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव। मत्कर्म कृन्मत्परमो मद्भक्तसङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः। यदक्षरपदभ्रष्टं मात्राहीनं
तु यत् भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्ग बिंदु मात्राणि पद पादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्य भावेन रक्ष रक्ष नारायण। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष नारायण। Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare Hare, Hare Rama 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 Hare Hare, Hare Krishna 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 Hare Hare, Hare Rama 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 Hare Hare, Hare Krishna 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 Hare Hare, Hare Rama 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 Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.